उक्तं कार्यं करोतु किन्तु तत्र नैराश्यं मा भवन्तु। नैराश्यस्य स्वीकारः न कर्तव्यः, नैराश्यं मा भवेत् मा भवेत्। अनेन श्लोकेन कथयति विविधैः पुनः पुनरपि प्रतिहन्यमाना प्रारभ्य उत्तमजनाः न परित्यजन्ति। उत्तमजनाः यदि प्रारम्भं कुर्वन्ति तदा न परित्यजन्ति, तदा कदापि परित्यजन्ति न। अतः अस्माभिः संस्कृतकार्यं कदापि न परित्यक्तव्यं, किन्तु केन प्रकारेण कर्तव्यं? स्वप्रेम कर्तव्यं, विना भारं कर्तव्यं, स्नेहं कर्तव्यं। यतः अस्माभिः अपि संसारकार्याणि अपि भवन्ति एव, अतः संसारकार्याणि कुर्वन्तः वयं सर्वे संस्कृतस्य कार्यमपि कुर्मः इति भावना वर्तते। यथा भगवद्गीतायां भगवता श्रीकृष्णेन कथितं वर्तते, तस्मात् सर्वेषु कालेषु माम् अनुस्मर युध्य च। माम् अनुस्मर युध्य च, युद्धं कुरु किन्तु मत्स्मरणमपि कुरु, मत्स्मरणं न त्याज्यम्। अतः अस्माभिः अपि संस्कृतस्मरणं कर्तव्यम्। अस्माकं कर्तव्यं तु वर्तते एव। अहं पाठयामि, पाठनम् अध्यापनं मम कार्यं। भवतां सर्वेषां यानि यानि कार्याणि सन्ति तानि तानि कार्याणि अस्माभिः कर्तव्यानि एव, किन्तु तानि कार्याणि कुर्वन्तः अपि स्वीकुर्वन्तः अपि संस्कृतस्य कार्यं कदापि न विस्मरेयुः इति कामनया सह विरमामि। जयतु संस्कृतं, जयतु भारतम्।